अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणा 62,सहस्रकोटिरूप्यकमूल्यसमन्वितानां विभिन्नानां युवकेन्द्रितोपक्रमाणां विहितं ह्यः अनावरणम्। तेन उक्तं भारतीय युवजनान् वैश्विककौशलगतावश्यकताभिः संयोजयेत् पीएम सेतु इत्येषा योजना। कर्पूरी ठाकुराभिधानमाश्रित्य निर्मीयमाणः कौशल विश्वविद्यालयः तदीयविचारान् अग्रे दृढतया प्रसारयेत् इत्यपि तदीयं वक्तव्यम्। मुख्य निर्वाचनायुक्तः ज्ञानेश कुमारः अद्य बिहार विधानसभा निर्वाचनम् आलक्ष्य कुर्यात् उपवेशनानि। पत्रकारवार्ताम् अपि। ह्यः राजनीतिकदलैः सह निर्वाचनमुद्दिश्य विहिता तेन समीक्षा। अपरत्र भाजपा इत्येतत् दलं तत्र प्रतिजनपदं परामर्शयात्रायोजनं कर्तुं सिद्धम्। लद्दाख प्रदेशे साम्प्रतं स्थितिः भद्रायते। केन्द्रप्रशासनानुसारेण लद्दाख वास्तव्यानां भूमिः, संसाधनम्, अभिज्ञानं च सर्वतः सुरक्षितम्। सेप्टेम्बर् मासे तत्रत्य घटनाक्रमार्थं केचन नेतारः उत्तरदायिनः। यथाशीघ्रं पुनरपि आरब्धः स्यात् संवादः। बिहारोत्तर प्रदेश, पश्चिम बंगाल, सिक्किम राज्येषु अतिवृष्टिः सम्भाव्यते। भारतीय ऋतुविज्ञान विभागेन प्रकाशितं सम्बद्धम् अनुमानम्। अपरत्र अरब सागरे समुत्पन्नः शक्तिचक्रवातः साम्प्रतं प्रवृद्धः। अथ क्रीडावार्तासु। अहमदाबाद क्रिकेट निकष स्पर्धायां भारतीय दलेन वेस्ट इण्डीज़ दलम् एकेन पर्यायेण अथ 40+ धावनाङ्कैः च सप्रभुत्वं पराजितम्। निकषद्वय समन्वितायां श्रृङ्खलायां प्रथमनिकषस्पर्धां एतां विजित्य भारतेन अग्रेसरत्वम् अधिगतमस्ति। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी 62,सहस्रकोटिरूप्यकमूल्यसमन्वितानां विभिन्नानां युवकेन्द्रितोपक्रमाणाम् अनावरणं ह्यः विहितवान्। तेन युवजनेभ्यः कौशलप्रदानस्य दिशि ऐतिहासिकपदक्षेपस्य अन्तर्गतं 60,000,कोटिरूप्यकाणां निवेशेन समग्रे हि देशे 1,000,संख्याकानां प्राशासनिकानाम् औद्योगिकप्रशिक्षणसंस्थानानाम् उन्नयनार्थं पीएम सेतु इत्येतस्य योजनाविशेषस्य समारम्भं कृतवान्। आज पीएम सेतु योजना की शुरुआत की गई है। देश भर में हमारे 1,000 से ज्यादा आईटीआई इंस्टीट्यूशंस को इसका फायदा होगा। पीएम सेतु योजना के माध्यम से इन आईटीआईज को अपग्रेड किया जाएगा। यहां नई मशीनें आएगी, आधुनिक मशीनें आएगी, इंडस्ट्री के ट्रेनिंग एक्सपर्ट्स यहां आएंगे। कारुकलम भी आज की और फ्यूचर की डिमांड के हिसाब से अपग्रेड होगा। एक तरह से पीएम सेतु योजना दुनिया की स्किल डिमांड से भी भारत के युवाओं को जोड़ेगी। तावत् प्रधानमंत्री उद्योगोन्मुख पाठ्यक्रमान् व्यावसायिकशिक्षाः च संवर्धयितुं बिहारराज्ये जननायक कर्पूरी ठाकुर कौशल विश्वविद्यालयस्य उद्घाटनम् अपि विहितवान्। प्रधानमंत्री नरेंद्र मोदी उद्घाटनकार्यक्रमे हर्षं प्रकटय्य सम्प्रार्थितवान् यत् राज्यस्य निवासिभिः जननायकवर्यस्य नाम्ना जायमानानां चौरकार्याणां विषये जागरूकैः भाव्यम् इति। प्रधानमंत्री नरेंद्र मोदी 34 राज्यानां केन्द्रशासितप्रदेशानां च नवोदय विद्यालयानाम् अथ एकलव्यादर्शावासीय विद्यालयेषु स्थापितानां 1200 व्यावसायिक कौशल प्रयोगशालानाम् उद्घाटनं कृतवान्। तदनु असौ बिहारराज्यस्य 4 विश्वविद्यालयेषु नूतनानां शैक्षणिकानुसन्धानसौविध्यानाम् आधारशिलां संस्थापितवान्। एतस्य अनन्तरं पटनानगरस्थितस्य बिहटा क्षेत्रे NIT इत्यस्य संस्थानस्य नवीनं परिसरमपि राष्ट्राय असौ समर्पितवान्। ततः प्रधानमन्त्री बिहारराज्ये पूर्वत्र शासनारूढ राष्ट्रिय जनतादलम् अभिलक्ष्य राज्यगतशिक्षाव्यवस्थायाः ध्वंसीकरणरूपम् आरोपमपि सबलं ख्यापितवान्।
मुख्य निर्वाचन आयुक्तः ज्ञानेश कुमारः अद्य बिहार विधानसभा निर्वाचनम् आलक्ष्य अनेकोपवेशनानि अथ पत्रकारवार्ताम् अपि कुर्यात्। तावत् ह्यः तेन राजनीतिकदलैः सह निर्वाचनम् उद्दिश्य विशिष्टं समीक्षोपवेशनम् अपि विहितम्। अपरत्र भाजपा इत्येतत् दलं तत्र प्रतिजनपदं परामर्शयात्रायोजनं कर्तुं सिद्धमस्ति इति विशेषः। गृहमन्त्री अमित शाहः अद्य महाराष्ट्रराज्यस्य यात्रायां भवेत्। तत्र असौ अहिल्यानगरस्य लोणीस्थले प्रवरशर्करा यन्त्रागारस्य विस्तृतक्षमतां लोकाय समर्पयेत्। गृहमन्त्री पद्मश्री पुरस्कारेण सम्मानितस्य डॉक्टर विठ्ठलराव विखे पाटिलस्य अथ पद्मभूषण सम्मानेन च अलङ्कृतस्य बालासाहेब विखे पाटिलस्य प्रतिमयोः अनावरणम् अपि कुर्यात्। तदनु मध्याह्ने गृहमन्त्री अमित शाह कोपरगांव इत्यत्र मल्टीफ्रिड कंप्रेस्ड बायोगैस प्लांट इत्येतस्य विशेष संयंत्रस्य लोकार्पणं कुर्यात्। एतेन सहैव गृहमन्त्रिणः प्रसिद्धे शिरडी साई बाबा इत्याख्ये मन्दिरे दर्शनस्य अपि कार्यक्रमः निर्धारितः अस्ति। केन्द्रीय गृहमन्त्री अमित शाहः ह्यः छत्तीसगढ़ प्रवासे आसीत्, यत्र असौ बस्तर जनपदस्य जगदलपुरस्थे लालबाग मैदान इत्यत्र आयोजिते दशहरा पर्वाश्रिते लोकोत्सव कार्यक्रमे सम्मिलितः अभवत्। इह अमितशाहेन जनसभा अपि सम्बोधिता। गृहमन्त्रिणा उक्तं यत् प्रशासनस्य समग्रमपि अवधानं देशात् नक्सलवादस्य साकल्येन समापनमस्ति। तदनुसारेण अग्रिमवर्षस्य मार्च मासान्तं यावत् नक्सलवादस्य समुन्मूलनं जायेत। असौ नक्सलवाद संलिप्तान् जनान् आलक्ष्य आह्वानं विहितवान् यत् ते समाजस्य मुख्यं परिदृश्यं प्रति प्रत्यावर्तिता भवेयुः इति। पूरा बस्तर विकास से महरूम रहा, विकास आप तक नहीं पहुंचा। इसका मूल कारण ये नक्सलवाद। मैं आज मोदी जी की ओर से आपको भरोसा दिलाना चाहता हूं कि 31 मार्च 2026 के बाद ये नक्सलवादी आपके विकास को नहीं रोक पाएंगे, आपके अधिकार को नहीं। केन्द्रीय वित्त मंत्री पदासीना निर्मला सीतारामन्वर्या ह्यः गुजरात राज्यस्य गांधीनगरे वित्तकोषाणाम् अनधियाचितराशेः अधिग्रहणार्थं मासत्रयस्य राष्ट्रव्यापिनः आपकी पूंजी आपका अधिकार इत्याख्यस्य जागरूकता अभियानस्य शुभारम्भं कृतवती। एतस्य अभियानस्य प्रयोजनम् आगोपभुक्तिकोषगत संग्रह विपण्यंशादि सम्पृक्तानाम् अनधियाचितसम्पत्तीनां जनेभ्यः प्रदानम् इति अस्ति। अवधातव्यं यत् अनेकवारं सूचनायाः अल्पताविषयत्वात् अथवा प्राचीनप्रतिवेदनानाम् अभावात् रूप्यकाणि अवरुद्धानि भवन्ति स्म। तया इतोपि उक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे देशस्य एकैकस्य नागरिकस्य मूलधनं सुरक्षितमस्ति। भारतप्रशासनं प्रतिबद्धं यत् नागरिकैः सञ्चितानि रूप्यकाणि तानेव नागरिकान् उत वा विधिगतोत्तराधिकारिणः यावत् प्रापयितुं शक्येत इति। अनुक्रमं तावत् वित्तमन्त्रिपदासीनया निर्मलावर्यया उक्तं यत् यस्य जनस्य रूप्यकाणि अवरुद्धानि उत वा तत्सम्बद्धानि प्रतिवेदनादीनि अदृश्यानि लुप्तानि वा सन्ति तदा एकस्याः एव सूचनायाः आधारेण निरीक्षणकार्यं जायेत अथ च उत्तराधिकारिभ्यः तानि रूप्यकाणि दीयेरन् इति। Everyone is going to get their money back. Just a little effort for you to approach saying, I have a problem, I don't have complete set of documents, मेरे पास इतना ही कागज है, निकालो मेरे अकाउंट जहां भी हो, हम ढूंढ कर निकाल कर आपको देंगे। ये हमारे आश्वासन है, हमारे कर्तव्य है और हम इसका वायदा ऑनरेबल प्रधानमंत्री जी को दे रखे हैं। इसीलिए गुजरात से आज मंगल शुरुआत हो रही है इस कैंपेन का। नातिचिरमेव पी चिदम्बरम् इत्यसौ एकस्मिन् साक्षात्कारक्रमे उक्तवान् यत् 2018 वर्षस्य नवंबर मासस्य 26 दिनाङ्के जातस्य
मुम्बई आक्रमणस्य अनन्तरं निर्णयविशेषः स्वीकृतः आसीत्, यस्मिन् कथितमासीत् यत् पाकिस्तानदेशे कदापि कस्यापि प्रकारकस्य आक्रमणं तत्र न भविष्यति। तद्वक्तव्यं वैदेशिकप्रबलतायाः मध्ये गृहीतः। एतस्य विचारस्य समर्थनं कांग्रेसदलस्य नेता मनीष तिवारी इत्यसौ अपि कृतवान्। अधुना भाजपा इत्येतस्य दलस्य प्रवक्ता संबित पात्रा इत्यसौ अपि आक्षिप्तवान् यत् निर्णयः सोनिया गान्धेः प्रबलतायां गृहीतः आसीत्। कांग्रेसदलस्य वरिष्ठनेता नटवरसिंहः स्वीयात्मकथायां लिखितवान् यत् तस्मिन् समये संयुक्तराज्यामेरिकादेशं पृष्ट्वा एषः निर्णयः स्वीकृतः आसीत् इति धिक्। यह सोनिया गांधी जी का ही डिक्टेशन था कि पाकिस्तान के खिलाफ किसी प्रकार की कार्यवाही न की जाए, पाकिस्तान के खिलाफ कुछ भी गतिविधि नहीं होनी चाहिए। यह सोनिया गांधी जी का ही डिक्टेशन था। मुझे तो आश्चर्य होता है कि भारतवर्ष जिसमें अदम्य साहस, अदम्य शौर्य है, उसके बावजूद भी सोनिया जी ने हिंदुस्तान को झुकाने का काम किया और पाकिस्तान को पनाह दिया। भाजपा इत्येतेन दलेन कांग्रेसनेत्रोः पी चिदम्बरम, मनीष तिवारी इत्येतयोः प्रदत्तवक्तव्यविरुद्धं वाक्प्रहारः विहितः। भाजपा इत्येतस्य दलस्य प्रवक्ता गौरव भाटियाः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे तु भारतस्य सेनाभ्यः स्वतन्त्रता प्रदत्ता। अथ सिन्दूराभियानानुगुणं पाकिस्तानदेशाय सन्देशः अपि प्रदत्तः। परं राहुल गान्धी विकासमार्गे सततं संवर्धमानं भारतं विदेशेषु सदैव तिरस्करोति इति। लद्दाख प्रदेशस्य लेह जनपदे साम्प्रतं स्थितिः भद्रायते। अनेकदिवसेभ्यः जनसञ्चरणरोधादेश प्रवर्तनवशात् तत्रत्याः जनाः गृहे बद्धाः आसन्, परन्तु अधुना जनाः गृहेभ्यः बहिरागत्य दैनन्दिनकार्येषु संलग्नाः दरीदृश्यन्ते। तत्रत्यानि आपणकानि पूर्ववत् उद्घाटितानि, जनसम्मर्दमयानि च आलक्ष्यन्ते। बिहारोत्तर प्रदेश, पश्चिम बंगाल, सिक्किम राज्येषु अतिवृष्टिः संभाव्यते। भारतीय ऋतुविज्ञान विभागेन सम्बद्धमनुमानं प्रकाशितमस्ति। अपरत्र अरब सागरे उत्पन्नः शक्ति इत्याख्यः चक्रवातः अपि प्रवृद्धः अस्ति। भारत वेस्ट इंडीज दलयोः मध्ये जातायाः क्रिकेट क्रीडायाः प्रथमनिकषस्पर्धायाः परिणामः ह्यः निकषस्पर्धायाः तृतीये एव दिवसे समाप्तः। अहमदाबादनगरे क्रिकेट क्रीडायाः निकषद्वयसमन्वितायाः शृङ्खलायाः प्रथमनिकषस्पर्धायां भारतीयदलेन वेस्ट इण्डीस् दलम् एकेन पर्यायेण अथ 40 धावनाङ्कैः च सप्रभुत्वं पराजितम्। एतस्यां हि स्पर्धायां शताधिकधावनाङ्कसमर्जनात् पश्चात् विपक्षिक्रीडकचतुष्कस्य निष्कासनं विधाय रवीन्द्र जडेजा इत्यसौ स्पर्धा क्रीडकः ख्यापितः जातः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।